नमस्कार। हम रत्नेश रजौरिया अपने लोकनिके समक्ष वाजसनेय जनउ मंत्र लऽ कऽ उपस्थित छी। जनउ गेठिया लिअ आ हाथमे राखि लिअ, गंगा जलसँ अभिषिक्त कऽ कऽ आ मंत्र पढ़ियौ। ओम भो ओम भुवः ओम स्वः ओम मह ओम जनः ओम तपः ओम सत्यम ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत् सहजं पुरस्तात् आयुष्यमग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। ओम भुः ओम भुवः ओम स्वः ओम मह ओम जनः ओम तपः ओम सत्यम ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत् सहजं पुरस्तात् आयुष्यमग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। ओम भुः ओम भुवः ओम स्वः ओम मह ओम जनः ओम तपः ओम सत्यम ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओम यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत् सहजं पुरस्तात् आयुष्यमग्रं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। एहि मंत्रसँ अभिमंत्रित कऽ कऽ जनउके धारण कऽ लेल जाय। जय मिथिला, जय मैथिल।